चौथो अध्याय। देवाश्चतुर्निकायाः तृतीयः पीतलेश्यः। दशाष्ट पंच द्वादश विकल्पाः कल्पोपपन्न पर्यन्ताः। इंद्र सामानिक त्रायस्त्रिंशत् पारिषद्यात्मरक्ष लोकपालानिक प्रकीर्ण काभियोग्य किल्बिषिकाश्चैकशः। त्रायस्त्रिंश लोकपालवर्ज्या व्यन्तरज्योतिष्काः पूर्वयोर्द्विन्द्राः पितान्तलेश्याः कायप्रविचारा आ ऐशानात्। शेषाः स्पर्शरूपशब्द मनः प्रविचारा द्वयोर्द्वयोः। परे प्रविचाराः पवनवासिनो सुर नागविद्युत सुपर्णाग्नि वात स्तनिदो दधि दिक्कुमाराः। व्यन्तराः किन्नर किं पुरुष महोरग गान्धर्व यक्ष राक्षस भूतपिशाचाः। ज्योतिष्काः सूर्याश्चन्द्रमसो ग्रह नक्षत्र प्रकीर्णा तारकाश्च मेरुप्रदक्षिणा नित्यगतयो नृलोके। तत्कृतः कालविभागः बहिरवस्थिताः वैमानिकाः कल्पोपपन्नाः कल्पातीताश्च उपर्युपरि। सौधर्मेशान सानत्कुमार माहेन्द्र ब्रह्मलोक लान्तक महाशुक्र सहस्रारे स्वानत प्राणत यो रारणाच्युतयोर्नवसु ग्रैवेयकेषु विजय वैजयन्त जयन्ता पराजितेषु सर्वार्थसिद्धे च। स्थिति प्रभाव सुख द्युतिलेशा विशुद्धि द्विन्द्रियावधि विषयतोधिकाः। गति शरीर परिग्रहाभिमानतो हीनाः। पीत पद्म शुक्ललेशा द्वित्रिशेषेषु प्राग्रैवेयकेभ्यः कल्पाः। ब्रह्मलोकालया लोकान्तिकाः। सारस्वतादित्य वन्यऋण गर्दतोय तुषिता व्याबाध मरुतो रिष्टाश्च विजयादिषु द्विचर्माः। औपपातिक मनुष्येभ्यः शेषास्तिर्यग्योनयः स्थितिः। भवनेषु दक्षिणार्धाधिपतीनां पल्योपम मर्ध्यतम्। शेषाणां पादोने असुरेन्द्रयोः सागरोपमधिकं च। सौधर्मादिषु यथाक्रमं सागरोपमे अधिके च। सप्त सानत्कुमारे विशेष त्रि सप्तदशैकादश त्रयोदश पंचदशभिरधिकानि च। आरणाच्युतार् दूर्ध्वमेकैकेन नवसु ग्रैवेयकेषु विजयादिषु सर्वार्थसिद्धे च। अपरा पल्योपममधिकं च सागरोपमे अधिके च। परतः परतः पूर्वा पूर्वानन्तरा नारकाणां च द्वितीयादिषु 10 वर्षसहस्राणि प्रथमायां। भवनेषु च व्यन्तराणां च परा पल्योपमं ज्योतिष्काणामधिकं। ग्रहाणामेकं नक्षत्राणामर्धं तारकाणां चतुर्भागः जगन्या त्वष्टभागः चतुर्भागः शेषाणाम्।